नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थाध्यायात् समुद्धृतः द्वितीयः श्लोकः अहमत्र पठामि। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः स कालेनेह महदा योगो नष्टः परं तपः। अथ श्लोकस्य पदच्छेदः। एवं परम्परा प्राप्तम् इमं राजर्षयः विदुः सः कालेन इह महदा योगः नष्टः परं तपः। अथ श्लोकस्य अन्वयः। हे परन्तप, एवं परम्परा प्राप्तम् इमं राजर्षयः विदुः सः योगः महदा कालेन इह नष्टः। अन्ते श्लोकस्य सारांशश्च। भो परन्तप, इत्थं परम्परया लब्धम् इमं योगं ऋषयः ज्ञातवन्तः एव आसन्। बहूनि संवत्सराणि यादेषु सत्सु योगमिदम् अस्मात् जगतः विनष्टं गतं च अस्ति। धन्यवादः।